रामेद गोकुलगदे प्रमदा प्रसक्ते होदानुपेद यमुना दमने मदन्ते स्वैरं समारमदि सेवगवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रगवासुदेवा। रामे अद गोकुलगदे प्रमदा प्रसक्ते हूद अनुपेद यमुनादमने मद अन्ते। रामेद गोकुलगदे प्रमदा प्रसक्ते हूदानुपेद यमुनादमने मदान्ते स्वैरं समारमदि सेवगवादमूढः दूतं न्ययुङ्क्त तव पौण्ड्रग वासुदेवा। स्वैरं समारमदि सेवगवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रग वासुदेवा। नारायणोऽहमवतीर्ण इहास्मि भूमौ दल्से किल त्वमपि मामगलक्षणानि उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायाम्। नारायणः अहम् अवतीर्ण इह अस्मि भूमौ। नारायणोऽहमवतीर्ण इहास्मि भूमौ दल्से किल त्वम् अपि माम् अगलक्षणानि दल्से किल त्वमपि मामगलक्षणानि उत्सृज्य तानि शरणं व्रज माम् इति त्वाम् उत्सृज्य तानि शरणं व्रज माम् इति त्वाम् व्रज मामिति त्वां दूतः जगाद सकलैः हसितः सभायां दूतो जगाद सकलैर्हसितः सभायाम्। दूतेद यादवदि यादवसैनिकैस्त्वं यादो ददर्शितवभू किल पौण्ड्रगीयम् तापेन वक्षसि कृदाङ्गमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलम्। दूते अद यादवदि यादवसैनिकैः त्वं यादः ददर्शित वपुः किल पौण्ड्रकीयम्। दूतेद यादवदि यादवसैनिकैस्त्वं यादो ददर्शितवपुः किल पौण्ड्रकीयम् तापेन वक्षसि कृद अङ्गम् अनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलम्। तापेन वक्षसि कृदाङ्गमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलम्। कालायसं निजसुदर्शनमस्य दोस्या कालानलोल्करकिरेण सुदर्शनेन शीर्षं जगर्तिदममर्दिदजास्य सेना तन्मित्रकाशिवशिरोभि चकर्तकाश्याम्। कालायसं निजसुदर्शनम् अस्यदः अस्य कालायसं निजसुदर्शनमस्य दोस्य काल अनल उल्कर किरेण सुदर्शनेन कालानलोल्करकिरेण सुदर्शनेन शीर्षं च। कर्थित ममर्दित च अस्य सेनाम्। शीर्षं च कर्तितममर्दित चास्य सेनाम्। तन्मित्र तन्मित्र काशिब शिरः अपि चकर्त काश्याम्। तन्मित्रकाशिबशिरोऽपि जकर्त काश्याम्। जाल्येन बालकगिराभि किलाहमेव श्रीवासुदेव इति रूढमधिश्चिरं स सायुज्यमेव भवदैक्यधियागतो भूत् को नाम कस्य सुहृदं कथमित्यवेयाद्। जाल्येन बालकगिरा अपि किल अहम् एव श्रीवासुदेव इति रूढमतिः चिरं सः। जाल्येन बालकगिराभि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं स सायुज्यम् एव भवद् ऐक्यधिया गतः अभूत्। कः नाम कस्य सुहृदं कथम् इति अवेयाद्। सायुज्यमेव भवदैक्यधिया गतो भूत् को नाम कस्य सुहृदं कथमित्यवेयाद्। काशीश्वरस्य तनयोद सुदक्षिणाख्या सर्वं प्रभुज्य भवदे विहिताभिचारा कृत्यानलं कमपि बाणरणादिभीदैर्भूतैः कदञ्चन वृदैः सममभ्यमुञ्चत्। काशी ईश्वर अस्य काशीश्वरस्य तनयः अद तनयोद सुदक्षिण आख्यः सुदक्षिणाख्या सर्वं प्रभूज्य भवदे विहित आभिचारः विहिताभिचारा। काशीश्वरस्य तनयोद सुदक्षिणाख्य सर्वं प्रभूज्य भवदे विहिताभिचार कृत्य अनलं कमपि बाणरण अधिभीदैः भूतैः कदञ्चन वृदैः समम् अभ्यमुञ्चत्। कृत्यानलं कमपि बाणरणादिभीदैर्भूतैः कदञ्चन वृदैः सममभ्यमुञ्चत्। तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्त्वमाशु विससर्जितकालचक्रम्। तालप्रमाणचरणाम् अखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितः अपि पौरैः तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूत उत्सवे किमपि नो चलितः विभो त्वं पार्श्वस्थम् आशु विससर्जितकालचक्रम्। द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमाशु विससर्जितकालचक्रम्। अभ्यापदत्यमिदधाम्नि भवन्महास्त्रे हाहेदि विद्रुतवती खलु घोरकृत्या। रोषासुदक्षिणमदक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमदाक्षीत्। अभ्यापतति अमितधामिनि अभ्यापतत्यमितधामिनि भवन्महा अस्त्रे हा हा इति विद्रुतवती खलु घोरकृत्या। अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हा हेति विद्रुतवती खलु घोरकृत्या। रोषाद् सुदक्षिणम् अदक्षिणचेष्टितं तं पुप्लोषचक्रम् अपि काशीपुरीम् अदाक्षीत्। रोषात् सुदक्षिणमदक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमदाक्षीत्। सकलु विविधो रक्षोगादे कृतोपकृति पुरा तव तु कलया मृत्युं प्राप्तुं तदा गलदां गदा। नरकसजीवो देशक्लेशं सृजन्नकरान्तिके स्लडिति हलिना युध्यन्नद्धा पपादतलाहदा। सः खलु विविधः रक्षोगादे कृत उपकृतिः पुरा कृतोपकृति पुरा तव तु कलया मृत्युं प्राप्तुं तदा गलदां गतः। सकलु विविधो रक्षोगादे कृतोपकृति पुरा तव तु कलया मृत्युं प्राप्तुं तदा गलदां गदा। नरकसजीवः देशक्लेशं सृजन् नगर अन्तिके स्लडिति हलिना युध्यन् अद्धा पपाद तलाहदः। नगरसजीवो देशक्लेशं सृजन्नगरान्तिके स्लडिति हलिना युध्यन्नद्धा पपाद तलाहदा। साम्बं कौरव्यपुत्री हरणनियमिदं सान्त्वनार्ती कुरूणा यादस्त्वद्वाक्यरोषो धृतकरिनगरो मोजयामास रामा। ते गात्या पाण्डवेयैरिति यदु पृतनाम्नामुजस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपदे तापशान्त्यै निषेवे। साम्बं कौरव्यपुत्री हरणनियमिदं सान्त्वनार्ती कुरूणां। साम्बं कौरव्यपुत्री हरणनियमिदं सान्त्वनार्ती कुरूणां यादः तद् वाक्य रोष उद्धृतकरि नगरः मोजयामास रामः। यादस्त्वद्वाक्यरोषोद्धृतकरिनगरो मोजयामास राम। ते गात्याः पाण्डवेयैः इति यदु पृतनां न अमुजः त्वं तदानीं। ते गात्या पाण्डवेयैरिति यदु पृतनां नामुजस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। तं त्वां दुर्बोधलीलं पवनपुरपदे तापशान्त्यै निषेवे।